प्रथमं भारतमातुः चरणारविन्दे मदीय नमस्कारान् समर्पयामि। केरलप्रान्तस्य अध्यक्ष उपाध्यक्षादि प्रमुखानां कृते मदीय नमस्कारान् समर्पयामि। शार्वरी नाम संवत्सरे श्रावणपूर्णिमा दिने सर्वेभ्यः कार्यकर्तृभ्यः मदीय संस्कृत दिन शुभाशयाः। संस्कृत सप्ताहावसरे विश्व संस्कृत प्रतिष्ठानेन संस्कृत भारत्या आयोजिता वैखरी नाम संस्कृत प्रभाषण परंपरा तत्र अद्य मह्यं प्रदत्तः विषयः संस्कृत कार्यकर्ता इति। अमुं विषयम् अवलम्ब्य यथामति वक्तुकामोऽस्मि। प्रारंभे आञ्जनेयस्य नमस्कारं कृत्वा अनन्तरं विषयं प्रति आगच्छामि। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। सेवा कार्य निरतस्य ज्ञानमूर्तेः आञ्जनेयस्य पादारविन्दे मदीय नमस्कारान् समर्पयामि। शीर्षके पदद्वयम् अस्ति। संस्कृतमिति एकं पदं, कार्यकर्ता इति एकं पदम्। अतः तस्मिन् विषये किञ्चित् अवलोकनं कुर्मः। अनन्तरम् आहत्य संस्कृतभारत्याः कार्यकर्तॄणां विषये, कार्यकरणविषये यथामति वक्तुकामोऽस्मि। आदौ कार्यकर्ता इति पदं स्वीकरोमि। तत्पूर्वं परिचितानां शब्दानाम् उल्लेखनं करोमि। कार्यं, कार्यकर्ता, कार्यपद्धतिः, अंशत्रयमपि वयं जानीमः एव। प्रथमं कार्यम् इति अस्ति। कार्यं नाम किम्? प्रयोजनदायकं यदस्ति, लाभदायकं यदस्ति, सामान्यतया तत् कार्यम् इति वदामः। किमपि प्रयोजनं भवति तद् कार्यम् इति वदामः, सामान्यलक्षणं। कार्यकर्ता इत्युक्ते किम्? कार्यं यः करोति सः कार्यकर्ता। किमपि प्रयोजनं ददाति इति एकं कार्यमस्ति, तत् कार्यं यः करोति सः कार्यकर्ता भवति। यदा कार्यम् इति स्वीकुर्मः तत्र द्विविधं कार्यम् अस्ति। एकं कार्यम् आर्थिकदृष्ट्या लाभदायकम् अस्ति। व्यापारादिकं कुर्वन्ति, आर्थिकदृष्ट्या लाभनिमित्तमेव तत् कार्यं कुर्वन्ति। द्वितीयम् एकं कार्यमस्ति समाजहिताय एकं कार्यं, समाजसेवाकार्यम् इति सेवाकार्यम् अस्ति।
यः कार्यं करोति, व्यापारदृष्ट्या यत् कार्यमस्ति तत् करोति, सः अपि कार्यकर्ता। समाज कार्यं करोति, सः अपि कार्यकर्ता एव। कारणं कार्यकर्ता एव कार्यस्य प्रधानः अस्ति। इदानीं व्यापारादि कार्यं यदस्ति आर्थिकदृष्ट्या लाभप्रदायकम् अस्ति, तत् कार्यं यः करोति तस्य गुणाः अपेक्षिताः सन्ति, योग्यता अपेक्षिता अस्ति। तस्य गुणाः के, अपेक्षिताः गुणाः के? कार्यं कर्तुं तस्य सामर्थ्यम् अस्ति, एकं। कार्ये श्रद्धा अस्ति, यः कार्यं ददाति, यत्र कार्यं कुर्मः तत्र अस्माकं विश्वासः अस्ति, तत्र अस्माकं यः कार्यं करोति तस्य सत्यसन्धता अस्ति। मुख्यतया एते अंशाः, एते गुणाः अपेक्षिताः सन्ति। कार्यकरणे तस्य सामर्थ्यं, तस्य विश्वासः अस्ति, अनन्तरं सत्यसन्धता अस्ति, तस्मिन् कार्ये श्रद्धा अस्ति। यदा एकः कार्यकर्ता यद्यपि आर्थिकदृष्ट्या लाभ संपादनार्थम् अथवा वेतन संपादनार्थं कार्यं करोति, सः अपि कार्यकर्ता एव। किन्तु तन्मध्ये यः आत्मार्थतया कार्यं करोति सः विशिष्टः कार्यकर्ता भवति। एकवारं वार्तापत्रिकायाम् एका वार्ता आगता। का वार्ता? एकः टाटा मोटर्स इति एका संस्था अस्ति, तत्र मेकानिक् अस्ति। तस्य कार्यालये कार्यं समाप्य गृहं प्रति गच्छन् अस्ति। मार्गे एकं कार्यानं स्थगितमस्ति। यः चालयति सः बहिः तिष्ठति, तस्य मुखे किञ्चित् दुःखमस्ति। तदा एषः मेकानिक् तस्य समीपं गत्वा, महोदय, कार्याने समस्या अस्ति वा, किमपि ट्रबल् अस्ति वा, किम् इति पृष्टवान्। तदा सः उक्तवान्, आम्, तत् स्टार्ट् न भवति, अतः कष्टमस्ति इति उक्तवान्। मेकानिक् उक्तवान्, अहं मेकानिक् अस्मि, अहं पश्यामि वा, समस्या निवारणार्थम् अहं प्रयत्नं करोमि इति उक्तवान्। अस्तु इति अनुमतिं दत्तवान्। तदा सः यन्त्रस्य परिशीलनं कृतवान्, का समस्या इति ज्ञातवान्, समस्यायाः परिहारं कृतवान्। इदानीं यानं स्टार्ट् अभवत्। तदा कार्यानस्य यजमानः महान् सन्तोषः, उचितसमये भवान् साहाय्यं कृतवान् इति धन्यवादमपि उक्तवान्। तेन सह धनं दातुं सः इष्टवान्, धनं तस्य पुरतः प्रदर्शितवान्। तदा सः मेकानिक् उक्तवान्, अहं धनं न स्वीकरोमि, धनार्थम् अहम् एतत् कार्यं न कृतवान्। यत् यानं भवान् चालयति तद् अस्माकं कम्पनी यानमस्ति। अतः यः अस्माकं कम्पनी यानं स्वीकरोति, उपयोगं करोति, तस्य कष्टं मा भवतु। यदि सः कष्टम् अनुभवति तदा
अस्माकं कंपनी नाम गच्छति तत्र अपकीर्तिः भवति। यद्यपि अहं कार्यं करोमि तत् मम कंपनी इति मम धारणा अस्ति, अतः भवान् सन्तोषेण गच्छतु इति उक्तवान्, धनं न स्वीकृतवान्। एतं विषयम् अग्रिमदिने यः कार्यानस्य यजमानः अस्ति सः लिखितवान् एक लघु आर्टिकल् रूपेण। तस्य मेकानिक् विषये सः प्रशंसां कृत्वा कंपनी विषये तस्य विश्वासः, आत्मार्थता तस्मिन् विषये सः उल्लेखनं कृतवान्। अग्रिमदिने सर्वे ज्ञातवन्तः यद्यपि सामान्यः अस्ति सः मनुष्यः मेकानिक्, किन्तु तस्य कार्यकरणे आत्मार्थता अस्ति। अतः सः बहु प्रसिद्धः जातः कंपनी मध्ये। कंपनी अपि तस्य सम्माननं करोति स्म। किमर्थं वदामि, यद्यपि लाभदृष्ट्या एक कंपनी अस्ति, तत्र यः कार्यं करोति तस्य आत्मार्थता अस्ति, तदा सः विशिष्टः कार्यकर्ता भवति। इदानीम् अन्यः अंशः अस्ति, सामाजिक कार्यं करोति, समाजसेवा कार्यम् इति कार्यमस्ति। समाजकार्यं यः करोति, पूर्वमहम् उक्तवान् कार्यकर्तृ गुणाः इति, अपेक्षिताः गुणाः इति, तेन साकं विशिष्टाः गुणाः अपेक्षिताः यः समाजकार्यं करोति तस्य। इदानीं कार्यकरणे सामर्थ्यम् आवश्यकमेव। यत् कार्यं करोति कार्ये श्रद्धा आवश्यकी एव। अनन्तरं कार्यविषये, संस्थायाः विषये विश्वासः आवश्यकः एव। तेन सह क्षमा इति एकः गुणः अपेक्षितः अस्ति। कारणं, यदा समाजकार्यं कुर्मः तत्र समाजे बहुविधजनाः भवन्ति। धनिकाः भवन्ति, निर्धनाः भवन्ति, ज्येष्ठाः भवन्ति, लघु बालकाः भवन्ति, भिन्नवयस्काः भवन्ति, अत्यन्तप्रमुखाः भवन्ति, अत्यन्तसामान्याः भवन्ति। तेषां मध्ये वयं कार्यं कुर्मः इति कारणेन यत्किमपि अभिप्रायम् आगच्छति कार्यकरणदृष्ट्या तत्सर्वं सोढ्वा श्रुत्वा वयं कार्यं कुर्मः। अनन्तरं लाभदृष्ट्या, नाम स्वलाभदृष्ट्या, एतत् करोमि चेत् एतस्य फलम् अहम् अनुभवामि, अतः एतदर्थम् अहं कार्यं करोमि, न, निस्वार्थतया अहं कार्यं करोमि। निस्वार्थता इति विशिष्टः गुणः आवश्यकः भवति। फलस्य विषये प्रतीक्षा नास्ति, नाम अहम् एतं फलम् अनुभोक्तुम् इच्छामि तदर्थमेव एतत् कार्यं करोमि, न, निस्वार्थतया कार्यं करोमि। अनन्तरं यत् कार्यं करोमि निष्ठया करोमि। एवं यदा वयं कार्यं कुर्मः तदा समाजसेवाकार्यम् उत्तमं कार्यम् इति वयम् अनुभवामः। वयं जानीमः एव इतोपि अधिकाः गुणाः अपेक्षिताः एव, तथापि द्वित्र मुख्यभूतगुणान् अहम् उक्तवान्। सेवा विषये
अस्माकं वेदेषु शास्त्रेषु उल्लेखः अस्ति एव तस्य महत्व विषये। अस्माकं पूर्वजाः ऋषिवराः मुनिवराः उक्तवन्तः एव सेवा हि परमो धर्मः इति। परोपकारार्थम् इदं शरीरम्। एतानि वचनानि प्रसिद्धानि एव, वयं जानीमः एव। तथापि अस्मिन् सन्दर्भे अत्यन्त तपस्विनां मध्ये द्वयोः वचनानि अहम् अत्र उल्लेखनं कर्तुम् इच्छामि। काञ्ची महास्वामिनः इति परमपूजनीय चंद्रशेखर सरस्वती स्वामिनः आसन्। अत्यंत विख्यातः तपस्विनः स्वामिनः सेवा विषये उक्तवन्तः सन्ति। सेवाकरणं महाभाग्यमस्ति। महाभाग्यं हि सेवाकरणम्। सेवाकरणस्य तस्य कार्यस्य लाभद्वयम् अस्ति। एकं तु अस्माकं चित्तशुद्धिः भवति। यदा अहम् उद्योगं करोमि, मम एक डिग्री अस्ति, अथवा अहम् अत्यन्त धनिकः अस्मि, एतत् सर्वं वैयक्तिकमस्ति। किन्तु यदा अहं सेवाकार्यं करोमि, एतान् विषयान् अहं विस्मृत्य यत् आवश्यकमस्ति तत् करोमि। उदाहरणार्थं वदामि, अस्माकं संस्कृतभारत्याः वर्गेषु, शिबिरेषु, प्रशिक्षणवर्गेषु वयं कार्याणि दद्मः। गणशः कुर्वन्तु इति। अलङ्कारः, वेदिकालङ्कारः इति दायित्वं भवति। भोजनव्यवस्था इति एकदायित्वं भवति। परिवेषणदायित्वं भवति। स्वच्छता इति एकदायित्वं भवति। पश्यतु, एकस्य गणस्य दायित्वमस्ति स्वच्छता। तस्मिन् गणे सम्यक् पठितवन्तः इति जनाः सन्ति, उत्तम उद्योगे सन्ति इति जनाः सन्ति, अत्यंत धनिकाः इति जनाः, किन्तु ते किं कुर्वन्ति? तत् मम कार्यम् इति स्वीकृत्य कार्यं कुर्वन्ति। अत्र अस्मिन् सन्दर्भे एकम् अनुभवम् अपि वक्तुम् इच्छामि। एकवारम् अस्माकं प्रशिक्षणसन्दर्भे एकस्य गणस्य दायित्वं दत्तवन्तः, स्वच्छता इति। तस्य गणस्य प्रमुखः एकः, सः MA संस्कृतं पठितवान् अस्ति, उत्तम उद्योगे अस्ति। सः किं कृतवान्? प्रतिदिनं 10 दिनानि अस्माकं प्रशिक्षणवर्गः भवति। प्रतिदिनं रात्रौ सर्वे जनाः निद्रार्थं गच्छन्ति, तदनन्तरं सः शौचालयं गत्वा स्वच्छतां करोति। यत् दायित्वमस्ति तत् अहं करोमि। तत्र अहं MA पठितवान्, उद्योगे अस्मि, चिन्तनं न। अतः एतत् सर्वं विस्मरामः। त्यागशीलता, एतादृश अंशान्, वैयक्तिक अंशान् वयं त्यक्त्वा समाजसेवां कुर्मः। अतः समाजसेवां यदा कुर्मः, तत्र वैयक्तिक प्रभावान् वयं त्यक्त्वा वयं कार्यं कुर्मः। विशिष्टं कार्यं तद्भवति।
अन्यं कदाचित् कार्यकरणसन्दर्भे अन्ये परिहासं कुर्वन्ति, कोपं प्रकटयन्ति, किमर्थम् एवं कुर्वन्ति, एवं भवति, प्रतीक्षानुगुणं जनाः न आगच्छन्ति कार्यक्रमे, तदा अस्माकं मनसि यद्यपि दुःखं भवति, किन्तु दुःखेन कार्यं त्यक्त्वा वयं न गच्छामः। स्वीकृतं कार्यं तस्य पूर्णफलप्राप्तिपर्यन्तं करोमि। अतः तत् कार्यं निष्ठा इति वदामः। निष्ठया वयं कुर्मः। आरम्भकाले शिबिरेषु 5 जनाः भवन्ति, तथापि वयं शिबिरं चालयामः। अतः एकनिष्ठा, अहं स्वीकृतवान्, एतत् कार्यम् अहं करोमि। अतः तादृशकार्यकरणेन स्वामिनः वदन्ति अस्माकं चित्तशुद्धिः भवति। चित्तशुद्धिः भवति चेत् आत्मज्ञानप्राप्तिः भवत्येव। अतः सेवाकार्यकरणेन प्रथमः लाभः अस्ति चित्तशुद्धिः। अहङ्कारः आगच्छति, अहं MA पठितवान्, सः भावः न भवति, अहं धनिकः न भावः न भवति। अतः अहं सर्वेषां मध्ये एकः कार्यकर्ता अस्मि, अहं कार्यं करोमि। एवम् अनन्तरं कार्यकरणं यदा कुर्मः, कार्यकरणानन्तरम् अस्माकं मनसि अनिर्वचनीयम् आनन्दं भवति, संतृप्तिः भवति। अतः आत्मशुद्धिः भवति, अनन्तरं संतृप्तिः आनन्दः अपि भवति। तत्र वेतनं नास्ति, आर्थिकदृष्ट्या लाभः न, किन्तु वैयक्तिकदृष्ट्या आत्मविकासार्थं तत्र लाभः अस्त्येव। अतः सेवा करणीया इति स्वामी विवेकानन्दः अपि वदति। सेवा इति वदामः करुणभावेन, करुणाम् अहं प्रदर्शयामि, पश्यतु अहं ददामि, एवं प्रकटनं सेवा न। करुणाभाव प्रदर्शनं कार्यं सेवा कार्यं न। सेवा कार्यम् एकम् उत्तमं कार्यमस्ति, तत् एकं साधनमस्ति। सेवा कार्यम् एकं साधनमस्ति। किं निमित्तं साधनम् अस्ति? आत्मज्ञानार्थम्, आत्मज्ञानप्राप्त्यर्थं तत् कार्यं साधनम् अस्ति। अतः कार्यकर्ता समाज सेवा कार्यं करोति, सः कार्यकर्ता आत्मज्ञानप्राप्तिमपि प्राप्नोति। अतः सेवा कार्यं महत्त्वपूर्णं कार्यमस्ति। कार्यद्वये व्यापारकार्यमस्ति, समाजसेवा कार्यमस्ति। तन्मध्ये महत्त्वपूर्णम् अस्ति सेवा कार्यं। तादृशं कार्यं यः करोति सः विशिष्टः कार्यकर्ता भवति। अन्यं पदमस्ति संस्कृतम् इति। संस्कृतं नाम दैवी वाक् इति वदामः। संस्कृतं देवभाषा इति वदामः। सत्यमेव, संस्कृते वेदाः सन्ति, शास्त्राणि सन्ति, ज्ञानभण्डारः एव इति वदामः। सर्वं सत्यं। संस्कृतं सर्वजनभाषा, सर्वेषां भाषा इति काञ्ची महास्वामिनः वदन्ति। संस्कृते विश्वे विद्यमानभाषाणां मध्ये संस्कृतशब्दाः सन्ति।
संस्कृतं सर्वेषां भाषा अस्ति। विश्वभाषासु संस्कृत शब्दाः सन्ति। संस्कृते अपूर्वा शक्तिः अस्ति। उच्चारणेन अपूर्वा शक्तिः भवति। संस्कृत साधनेन वयं विश्वम् एकत्र आनेतुं शक्नुमः। एकमत्यम् ऐकमत्यम् आनेतुं शक्नुमः। ऐक्यमत्यम् आनेतुं शक्नुमः इति स्वामिनः वदन्ति। अतः संस्कृतस्य महत्त्वमस्ति। संस्कृतं सर्वेषां भाषा। संस्कृतं सर्वासु भाषासु संस्कृतम् अस्त्येव। संस्कृतशब्दाः सन्त्येव। तेन कारणेन सर्वान् विश्वे विद्यमानान् सर्वान् एकत्र आनेतुम् एतस्य शक्तिः अस्ति एव। एवं स्वामिनः स्वामी विवेकानन्दः अपि उक्तवान् अस्ति, संस्कृत शब्द उच्चारणेन एव अपूर्वां शक्तिं वयं प्राप्नुमः। अस्माकं गौरवं भवति, अस्माकं बलं भवति, मनोबलं भवत्येव। न केवलम् अस्माकं सम्पूर्ण परम्परायाः बलं भवति। अस्माकं परम्परायाः वंशस्य कीर्तिः भवति, गौरवं भवति, शक्तिः भवति, अनन्तरं बलं भवति संस्कृत शब्द उच्चारणेन इति स्वामिनः उक्तवन्तः। अतः संस्कृतस्यापि वैशिष्ट्यं जानीमः। समाजकार्यकरणविषये अपि वयं जानीमः। द्वयमपि अत्यन्तं महत्त्वभूतमस्ति। केवलं संस्कृतविषये जानीमः तदपि महत्त्वपूर्णं। सेवाकार्यविषये जानीमः कुर्मः तदपि महत्त्वपूर्णं। द्वयमपि अस्ति चेत् किं वा वक्तव्यं तस्य महत्त्वविषये। अतः संस्कृतकार्यकर्ता यदा वदामः, संस्कृतविषये संस्कृतविकासार्थं स्वार्थभावनां विना निष्ठया यः कार्यं करोति, क्षमागुणेन यः कार्यं करोति, सः संस्कृतकार्यकर्ता भवति। तादृशकार्यकर्तारः संस्कृतभारत्याः कार्यकर्तारः सन्ति। अहर्निशम् अनवरतं संस्कृतविषये चिन्तनं कुर्वन्ति, संस्कृतकार्यविषये चिन्तनं कुर्वन्ति। अहं कथं करोमि इति प्रतिदिनं प्रतिक्षणं चिन्तनं कुर्वन्ति। एकैकः अपि तादृशकार्यकर्तॄणां कार्यविषये वयं जानीमः एव। तथापि एतस्मिन् सन्दर्भे अहं मम अनुभवं कार्यकर्तॄणां विषये कथं योगदानं कृतवन्तः, कार्यं कृतवन्तः, संस्कृतभारत्याः कार्यं कृतवन्तः इति अहं वक्तुम् इच्छामि, उपस्थापनं कर्तुम् इच्छामि। स्थालीपुलाकन्यायेन द्वित्रान् अंशान् अत्र वदामि। चेन्नैनगरे आरम्भकाले पत्राचारद्वारा संस्कृतम् इति आरम्भः जातः। चेन्नैनगरस्य कार्यदृष्ट्या विशिष्य चेन्नैनगरम् अन्य तमिळ्नाडु राज्ये विद्यमानस्थानेषु अपि कार्यमासीत्। किन्तु चेन्नैनगरस्य पत्राचारकार्यस्य दायित्वम् एकः ज्येष्ठः स्वीकृतवान्। सः ज्येष्ठः केन्द्रसर्वकारे उन्नत उद्योगे कार्यं कृत्वा निवृत्तः, किन्तु पूर्णदायित्वं स्वीकृत्य
ये पत्राचारे पठन्ति तेषां कृते बहु साहाय्यं कृतवान्। वर्गस्य आयोजनं कृतवान्, वर्गविषये सूचनां ददाति, यदा कदाचित् ते दूरवाणीं कुर्वन्ति चेत् तेषां साहाय्यं करोति, परीक्षां चालयति, परीक्षापत्राणि प्रेषयित्वा यदा तेषां प्रमाणपत्रम् आगच्छति एक लघु कार्यक्रमं कृत्वा तत् करोति, संपूर्णं कार्यं सः करोति। तस्मिन् सन्दर्भे आरम्भकाले भाषाद्वयमेव आसीत् माध्यमम्, एकं तु कन्नडमाध्यमम् आसीत्, आङ्ग्लमाध्यमम् आसीत्। अत्र तमिळ्नाडु मध्ये बहवः आङ्ग्लमाध्यमेन पठितवन्तः। एकैकस्य वर्गस्य आयोजनं कृत्वा कापि समस्या अस्ति तस्य निवारणं करोति। एवं पूर्णं समयं सः एतदर्थं दत्तवान्। अनन्तरं पत्रिकासु प्रकटनमपि करोति, अड्वर्टैस्मेण्ट् अपि कृत्वा स्वव्ययेन कृतवान् अस्ति। एतादृशः आदर्श ज्येष्ठः कार्यं कृतवान्। अन्यः एकः तिरुचि मध्ये सः स्टेशन् मास्टर् आसीत्। वयं शिबिरं चालयामः, अनन्तरं वयं सर्वान् पत्राचारे योजयितुं प्रयत्नं कुर्मः। तदा एकवारम् अभियानरूपेण वयं चिन्तितवन्तः अधिकान् जनान् योजयामः इति। सः स्टेशन् मास्टर् अस्माकं शिबिरम् आगतवान्। अनन्तरं सः उक्तवान्, अहं 100 जनान् योजयामि। स्टेशन् मास्टर् इति कारणेन तस्य परिचिताः सन्ति, मित्राणि, अनन्तरं तत्र आगच्छन्ति गच्छन्ति, भिन्नभिन्नकार्येषु तस्य सम्बन्धः अस्ति। तेन कारणेन बहूनां सामाजिकानां सम्पर्कः अस्ति। सर्वान् सः अत्र योजितवान्। लास्ट् डेट् अभवत्, अन्तिमदिनं 99 जनान् योजितवान्। इतोपि एकः योजनीयः, कारणं तस्य सङ्कल्पः 100 जनाः योजनीयाः इति। सः स्वपत्नीं योजयित्वा 100 जनानाम् अप्लिकेशन् दत्तवान्। निष्ठा। एतत् कार्यमहं स्वीकृतवान्, तत् कार्यमहं साधयामि। एका कार्यकर्त्री पत्राचारे ये पठन्ति तेषां साहाय्यं करोति। स्वगृहे प्रतिदिनं मध्याह्नसमये सामान्यं गृहिण्यः आगच्छन्ति, तासां कृते प्रतिदिनं वर्गं चालयति। एवं व्यवस्थादृष्ट्या वा भवतु, शिक्षणदृष्ट्या वा भवतु, प्रचारात्मकदृष्ट्या वा भवतु, अस्माकं कार्यकर्तारः कार्यं कृतवन्तः सन्ति। तत्र अहं स्टेशन् मास्टर् अस्मि, अन्येषां सम्पर्कं न करोमि, कथम् अहं पृच्छामि, कथं धनं पृच्छामि, न। एतत् कार्यम् उत्तमं कार्यमस्ति, संस्कृतकार्यम् एकम् ईश्वरीयं कार्यमस्ति। अहम् आत्मार्थतया करोमि इति कृतवन्तः सन्ति। अन्यम् एकम् उदाहरणं वक्तुमिच्छामि। प्रशिक्षणवर्गः उत्तण्डी इति स्थाने चेन्नै नगरात् बहिः अस्ति, महाबलिपुरं गमनमार्गे अस्ति, तत्र आसीत्। तत्र पाचकः प्रतिदिनं किं करोति, प्रातः आगच्छति, सायंकाले 5 वादने पुनः गच्छति। कारणं तस्य गृहं बहु दूरे अस्ति, रात्रौ कष्टं भवति, अतः सः 5 वादने कार्यं समाप्य गच्छति। इदानीं पश्यतु, रात्रिभोजनं सर्वं सिद्धं भवति, सामान्यं भोजनसमयः 8 वादनं भवति, 8:30 वादनं भवति। भोजनं समाप्य सर्वे कार्यकर्तारः अग्रिमदिनविषये सर्वं चर्चां कुर्वन्ति। अग्रिमदिन प्रातःकाल अल्पाहारार्थं पात्राणि आवश्यकानि। सेविकाः अपि गच्छन्ति, पाचकः अपि गच्छति। अनन्तरं
तत्र पात्राणि भवन्ति स्वच्छता निमित्तम् अस्माकं कार्यकर्तारः ये शिक्षकाः सन्ति ते ये प्रबन्धकाः सन्ति सर्वे मिलित्वा पात्रप्रक्षालनं कृतवन्तः। एतत् मम कार्यं नास्ति, अहं शिक्षणप्रमुखः अस्मि, अहं शिक्षणमेव करोमि, न, सः भावः न। या कापि समस्या अस्ति, यत्किमपि कार्यम् अवशिष्टमस्ति, कर्तव्यमस्ति, अहं करोमि। एतदेव अहं करोमि इति न, सर्वं कार्यम् अहं करोमि। शिक्षणं तदपि करोमि, पत्रप्रक्षालनं तदपि करोमि, स्वच्छता कार्यं तदपि करोमि। यत्र आवश्यकता अस्ति, यत् कार्यं करणीयमस्ति तदहं करोमि। एवम् अस्माकं कार्यकर्तारः कृतवन्तः सन्ति। तत्र अन्य एकः विषयः अस्ति। रात्रौ एका प्रथमदिने आरम्भः जातः, द्वितीयदिने रात्रौ एका आगत्य कोऽपि इतस्ततः गच्छति इति एका भगिनी उक्तवती। अतः रक्षककार्यमपि आसीत्। सामान्यं 10 जनाः एव कार्यकर्तारः तत्र। सर्वाणि कार्याणि ते कृतवन्तः। शिक्षणकार्यं कृतवन्तः, प्रबन्धककार्यं कृतवन्तः, पात्रप्रक्षालनकार्यं कृतवन्तः, रात्रौ रक्षककार्यमपि कृतवन्तः। किमर्थं वदामि? एकमेव कार्यमिति न, संस्कृतभारत्याः कार्यकर्तारः इत्युक्ते सर्वाणि कार्याणि ते कर्तुं समर्थाः। तस्मिन् विषये ते संकोचं न अनुभवन्ति। मम कार्यं न इति न वदन्ति, सर्वं कार्यं मम कार्यम् इति आत्मार्थतया कुर्वन्ति। तादृशं कृतवन्तः। एक अन्य अनुभवः अस्ति प्रशिक्षणविषये। पाण्डिचेरी मध्ये यदा प्रशिक्षणं चालितवन्तः एक इंजिनियरिंग कॉलेज मध्ये, प्रथमदिनम् अभवत् समाप्तं। तत्र संख्या शिबिरार्थिनः 1200 जनाः। तत्र शताधिकाः भगिन्यः, अन्ये पुरुषाः। द्वितीयदिने कम्युनिस्ट् दलतः एक गणः आगत्य बहु कोलाहलस्य आरम्भं कृतवन्तः। आरक्षकं सर्वम् आहूतवन्तः, किन्तु बहु कोलाहलं स्थगितम्। इतः परम् अत्र न करणीयम्। तत्र एकः अपि अस्तु एतादृश समस्या अस्ति अहं गच्छामि इति एकः शिबिरार्थी अपि न गतवान्। पूर्णतया तत्रैव अस्माभिः सह ते स्थितवन्तः। अनन्तरं झटिति अस्माकं ज्येष्ठाः चेन्नई मध्ये चालयितुं व्यवस्थां कृतवन्तः। पाण्डिचेरीतः चेन्नई गन्तुं यानव्यवस्था अपि अभवत्। 1200 जनाः अपि चेन्नई आगत्य प्रशिक्षणं प्राप्तवन्तः। इदानीमपि तत्र ये पठितवन्तः शिबिरम् आगतवन्तः, शिबिराणि चालयन्ति, संस्कृतकार्याणि कुर्वन्ति। किमर्थं वदामि? समस्या आगच्छति, तत्र धैर्येण वयं सम्मुखीकुर्मः, समस्यायाः निवारणं कुर्मः। तादृश गुणः अस्ति संस्कृतभारत्याः कार्यकर्तॄणाम्। अन्यस्य एकस्य विषये वक्तुम् इच्छामि। शिबिरचालनविषये वदामि। वयं 10 दिनानि चालयामः, अमुकसमये चालयामः, अमुकस्थाने चालयामः, वयं जानीमः एव। एका भगिनी शिबिरस्य सम्भाषणशिबिरस्य आरम्भं कृतवती। 5 दिनानि गतानि। 6 दिनं प्रातः भगिन्याः पत्युः अनारोग्यं। चिकित्सालयं गतवान्, एषापि गतवती। ते उक्तवन्तः ICU मध्ये स्थापनीयम् इति। ICU मध्ये आसीत्। शिबिरसमयः 2 तः 4 मध्याह्ने। सामान्यं जनाः किं कुर्वन्ति? एवम् अद्यारभ्य शिबिरं न भवति, अतः पुनः अहं सूचयामि, तदा वयं पठामः इति।
वदन्ति अन्यत्र, किन्तु अस्माकं कार्यकर्त्री अस्ति, संस्कृतभारत्याः कार्यकर्त्री अस्ति, तस्याः निष्ठा अस्ति। तेन कारणेन सा किं कृतवती, शिबिरसन्दर्भे स्वमातरं चिकित्सालये उपावेश्य शिबिरं चालयित्वा अनन्तरं चिकित्सालयं गतवती 5 दिनानि अपि। किमर्थं वदामि, अन्येषां दृष्ट्या एतत् किमर्थम् एवं करोति, उन्मादः वा इत्यादिकं पृच्छन्ति, किन्तु तस्याः निष्ठा। अहम् एकं कार्यं स्वीकृतवान् अथवा स्वीकृतवती, कार्यतः मम उक्तिः नास्ति, समापनपर्यन्तं करोमि। एवं एका भगिनी एव कृतवती इति न, एवं बहवः जनाः कृतवन्तः सन्ति विभिन्नसन्दर्भेषु। अन्यस्य एकस्य उदाहरणं वक्तुमिच्छामि। वर्षद्वयपूर्वम् एकः कार्यक्रमः आसीत्, कार्यक्रमार्थम् अहं गतवान्। कार्यक्रमे भाषणं समाप्य अहम् अधः आगतवान्। तदा एकः युवकः मम समीपम् आगत्य मां पृष्टवान्, भवान् मां स्मरति वा इति। किञ्चित् पश्यन्नासं, चिन्तयन्नासं, किन्तु कः इति न स्फुरति। अहं पृष्टवान्, कृपया भवान् वदतु इति। तदा सः उक्तवान्, भवान् एकं शिबिरं चालितवान् IIT मध्ये, तदा अहं शिबिरे आसम्। मम माता आसीत्, मम पिता आसीत्, मम अनुजः अपि आसीत्, अहमपि आसम्। तदा अहं 6ठ वर्गे पठन् आसम्। इदानीम् इंजिनियरिंग समाप्य अहं विदेशे उद्योगं कुर्वन् अस्मि। इदानीं विदेशेपि संस्कृतभारत्याः कार्यं करोमि इति। अनन्तरं सः आहूतवान् मां, मम गृहम् आगच्छतु इति। अग्रिमदिनम् अहं तस्य गृहं गतवान्, मातरं पितरं दृष्टवान्। तदा सम्भाषणम् आसीत्। अस्मिन् सन्दर्भे बालकस्य, युवकस्य पितामहः विख्यातः प्रसिद्धः संस्कृतपण्डितः, मातामहः अपि विख्यातः संस्कृतपण्डितः। केरळे पुन्दानस्य ज्ञानपानम् इति पद्यं बहु प्रसिद्धं। ज्ञानपानस्य संस्कृत अनुवादं कृतवान् अस्ति एतस्य युवकस्य पितामहः। मातामहः कामधेनु इति, कथं सुलभतया संस्कृतं पठनीयम् इति एकं पुस्तकं लिखितवान् अस्ति, विशारेड्डी महोदयः इति, बहु प्रसिद्धः। तथा मम महान् सन्तोषः। यदा वयम् एकं शिबिरं चालयामः तदा एव कार्यकर्तारः भवन्ति इति न, झटिति सर्वे संस्कृतकार्यं कुर्वन्ति इति न, किन्तु तेषाम् अन्तरङ्गे कार्यविषये, संस्कृतविषये अभिमानः भवति, इच्छा अपि भवति। यदा सन्दर्भः आगच्छति तदा कार्यं कुर्वन्ति। एवं बहूनि उदाहरणानि, केवलं मम इति न, सर्वेषां कार्यकर्तॄणाम् अनुभवं पृच्छामः चेत् ते वदन्ति कथं जनाः प्रतिक्रियां प्रकटयन्ति इति। इदानीं कोरोना कारणेन सर्वे गृहे एव तिष्ठन्ति, गृहस्थाः सन्ति, बहिर्गन्तुं कष्टम् अनुभवन्ति जनाः। किन्तु अननुकूलवातावरणम् इति वदन्ति अन्ये, किन्तु संस्कृतभारत्याः दृष्ट्या अनुकूलं वातावरणम् अस्ति। इदानीं सर्वत्र सर्वेषु प्रदेशेषु प्रान्तेषु ऑनलाइन द्वारा संस्कृतवर्गान् चालयन्ति अस्माकं कार्यकर्तारः। विशिष्य एकः नूतनः प्रयत्नः कृतः अस्ति। IIT रूर्की मध्ये इदानीं शिबिर संस्कृतपाठनं चलति। तत्र
शिक्षकाः पञ्चशः तेषां साहाय्यार्थं टेक्निकल टीम एकमस्ति तत्र दशाधिकाः जनाः सन्ति एवं इदानीमपि जनाः कार्यरताः सन्ति इतोपि एकस्य उदाहरणं वक्तुम् इच्छामि कार्यकर्ता इति यदा भवति अस्माकं दृष्टिः कार्यविषये भवति कार्यं प्रति जनान् आनेतुं प्रयत्नः करणीयः इति चिन्तनमपि भवति सामान्यं पूर्वं LIC एजेंट अस्ति किल तेषां विषये वदन्ति एवं कमपि पश्यति पृच्छति चेत् झटिति सः किं करोति पॉलिसी विषये उपस्थापनं करोति भवान् एक पॉलिसी स्वीकरोतु इति तया दृष्ट्या एषः संस्कृतं पठति चेत् उत्तमम् एतम् अथवा एताम् अहं संस्कृतं प्रति आनयामि इति एकैकस्यापि दृष्टिः भवेत् एवम् एकस्य महोदयस्य दृष्टिः आसीत् सः एक वित्तकोशे कार्यं करोति ग्रामे तस्य शाखा अस्ति ग्रामीणाः आगच्छन्ति बहु साहाय्यं करोति तदा एकः युवकः आगतवान् पित्रा सह तेन सह सम्भाषणं कृतवान् भवान् किं करोति इति वृथा अस्मि दशमवर्गपर्यन्तं पठितवान् अग्रे न पठितवान् सौकर्यं नास्ति चिन्ता मास्तु भवान् आगच्छतु अहं पठनार्थं व्यवस्थां करोमि इति उक्तवान् पिता अपि अङ्गीकृतवान् सः तदा राजपालये एकमासे वर्गः आसीत् तत्र योजितवान् सः अनन्तरं 7 वर्षाणि यावत् पूर्णकालिकरूपेण कार्यं कृतवान् इदानीं कार्यकरणसन्दर्भे MA समाप्य एकस्मिन् विद्यालये उद्योगं करोति समानग्रामतः एका भगिनी अपि आगतवती सा अपि वर्गम् आगतवती प्रशिक्षणं प्राप्तवती 7 वर्षाणि कार्यं कृतवती इदानीम् एकस्मिन् महाविद्यालये कार्यं करोति किमर्थं वदामि अस्माकं दृष्टिः भवेत् ये संस्कृततः दूरे सन्ति तान् सर्वान् संस्कृतं प्रति आनयामि इति एकैकस्य प्रयत्नः भवेत् यदि एवं वयं प्रयत्नं कुर्मः तदा अस्माकं कार्यस्य संघटनस्य बलं भवति संघटनं दृढं भवति तादृश कार्यम् अस्माकं दायित्वमस्ति तादृश कार्यकर्तारः सन्त्येव नूतनानां कार्यकर्तॄणां निर्माणमपि कार्यकर्तॄणाम् इदानीन्तन कार्यकर्तॄणां दायित्वमस्ति अतः वयं नूतनान् जनान् अपि आनयामः सामान्यं जनाः पृच्छन्ति पठामि चेत् किं प्रयोजनम् इति इदानीम् उद्योगः भवत्येव उदाहरणानि वक्तुं शक्नुमः भवान् अग्रे पठतु MA पठतु PhD पठतु पठनार्थं सौकर्यमस्ति एकः चार्टर्ड अकौण्टेण्ट् अस्माकं शिबिरम् आगतवान् अनन्तरं पत्राचार्ये पठितवान् अनन्तरं MA लिखितवान् अनन्तरं PhD मद्रास् यूनिवर्सिटी मध्ये प्राप्तवान् एवं बहुजनाः सन्ति इदानीमपि बहुजनाः MA पठन्ति एवं पठितुं व्यवस्था अस्ति यदि पठति उद्योगः अस्ति एव अनन्तरं संस्कृतेः रक्षणार्थम् उद्योगप्राप्तिः संस्कृतिरक्षणम् अनन्तरम् आत्मविकासः इदानीं ये कार्यं कुर्वन्ति तेषाम् अनुभवं पृच्छन्तु अहं मम विषये वदामि पूर्वम् अहं सुलभकोपी अस्मि शीघ्रं मम कोपः आगच्छति यदा अहं शिबिरचालनार्थम् आरम्भं कृतवान् तदारभ्य मन्दं मन्दं मम स्वभावपरिवर्तनं जातं सर्वथा मम मुखं किञ्चित् कठोर मुखं भवति किन्तु अस्माकं पद्धतिः अस्ति कार्यपद्धतिम् अवलम्ब्य यदा वयं कार्यं कुर्मः असन्मुखाः कार्यं कुर्मः अतः वैयक्तिक दोषगुणाः गच्छन्ति
किन्तु उत्तमगुणाः आगच्छन्ति, अस्माकं जीवनं परिष्कृतं जीवनं भवति। एवम् अस्माकं कार्यकर्तॄणां विकासः अस्ति। एतत् सर्वं इतोपि करणीयम्। एतावत् कृतवन्तः इति न, इतोपि करणीयानि कार्याणि अधिकानि सन्ति। अतः पूर्वं जनान् उन्मुखीकृत्य वयं गतवन्तः, अन्विष्य गतवन्तः। कालः परिवर्तितः, जनाः इदानीम् अस्मान् प्रति, अस्मान् ज्ञात्वा संस्कृतोन्मुखाः आगच्छन्ति। तेषां रक्षणं, कार्यकर्तृरूपेण तेषां परिवर्तनम्, अनन्तरम् उन्नतस्थानप्राप्तिपर्यन्तं समाज सेवा कार्यनिरताः भवेयुः। तादृश निमित्तं वयं प्रयत्नं कुर्मः। एतत् सर्वम् असाध्यं कार्यं न, सर्वं साध्यं कार्यमस्ति। सर्वथा संस्कृतभारत्याः भूतपूर्व अध्यक्ष महोदयः माननीय सूर्यनारायणराव महोदयः आसीत्। भवन्तः वयं जानीमः। सर्वथा सः अस्माकं मेलनेषु वदति, संस्कृतभारत्याः विकासः तस्य कारणं किम् इति पश्यामः। कार्यकर्तॄणां तपः, कार्यकर्तॄणां निष्ठा, तदेव अस्माकं मूलधनम् अस्ति इति। अतः इदानीन्तनकार्यकर्तारः वयं नूतनकार्यकर्तॄणां निर्माणार्थं तपः आचरामः, निष्ठया तत् कार्यं कुर्मः। तस्य कार्यसिद्धिः भवत्येव। स्वामी विवेकानन्दः उक्तवान् अस्ति, take up one idea, make that one idea your life, dream of it, think of it, live on that idea. Let the brain, the body, muscles, nerves, every part of your body be full of that idea, and just leave every other idea alone. This is the way to success, and this is the way great spiritual giants are produced. अतः स्वामी विवेकानन्दस्य वचनानुसारं वयम् एकं विषयं स्वीकुर्मः, अस्माकं जीवन विषयम् एकं स्वीकुर्मः, संस्कृतम् इति विषयं। संस्कृतपठनं, संस्कृतपाठनं, संस्कृतप्रचारकार्यं, संस्कृतभारत्याः कार्यं, संस्कृतभारती इति सङ्घटनस्य कार्यं मम जीवनकार्यम् इति अहर्निशं चिन्तनं कुर्मः। तस्य वर्धनार्थं सम्पूर्ण अस्माकं शक्ति उपयोगं कुर्मः। तद्वारा सङ्घटनस्यापि विकासः भवति, कार्यसिद्धिः भवति, अस्माकमपि आत्मविकासः भवति। तद्वारा निरन्तरं वयं कार्यं कुर्मः। अस्माकं कार्यकरणेन विश्वकल्याणमपि भवति। संस्कृतभाषा विश्वकल्याणस्य साधनरूपा अस्ति। तदर्थं वयं तस्याः भाषायाः संरक्षणार्थं, प्रचारार्थं, संभाषणार्थं संस्कृतभारत्याः लक्ष्यमस्ति किल। संस्कृतं जनभाषा अस्ति, सर्वजनभाषा अस्ति। संभाषणतः शास्त्रपर्यन्तमिति तत् लक्ष्यं साधयितुम् अहर्निशम् अनवरतं प्रयत्नं कुर्मः इत्युक्त्वा अवकाशं दत्तवद्भ्यः ज्येष्ठेभ्यः श्रोतॄणां सर्वेषामपि कृते मदीय नमस्कारान् निवेद्य वदतु संस्कृतं जयतु भारतं। नमस्कारः।